अथ इति शब्दः आरम्भे प्रयुक्तः अस्ति इति कारणात् मङ्गलं भवति इत्युच्यते। कश्चित् श्लोकः अस्ति खलु, ओङ्कारश्चातशब्दौ च द्वावेतौ ब्रह्मणः पुरा कण्ठं भित्त्वा विनिर्यातौ तस्मात् माङ्गलिकौ स्मृतौ इति। ओङ्कारः अथ शब्दः सृष्टिप्रारम्भे एव ब्रह्मणः कण्ठं भित्त्वा बहिरागतौ, अतः द्वौ अपि माङ्गलिकौ इत्यर्थः। तस्मात् अथ शब्दोच्चारेण मङ्गलाचरणं जायते इति अस्माकं परम्परायाम् अस्ति। तस्मात् तत्र अथ शब्देन मङ्गलमस्ति इति उच्यते। योगानुशासनम् इत्यस्ति। योगस्य अनुशासनम् अत्र क्रियमाणमस्ति इति दृश्यते। अनुशासनं नाम पूर्वं प्रतिपादितस्य एव पुनरिदानीं प्रतिपादनम् अनुशासनं भवति। योगानुशासनम्। अर्थात् अस्य ग्रन्थकारस्य कालादपि पूर्वकालात् एतत् योगशास्त्रं प्रवृत्तमेव अस्ति इत्यर्थः। भारतीयानां कालचिन्ता कथमस्ति इति चेत्, कालः नाम अनादिः इति। तत्र प्रारम्भबिन्दुः अत्र अस्ति इति वक्तुं नैव शक्यते। तस्मात् शास्त्रस्य प्रारम्भः कदा इति चेत् केनापि तत् वक्तुं न शक्यते। तत् चक्रवत् परिवर्तते। चक्रस्य प्रारम्भबिन्दुः कुत्र इति कोऽपि वक्तुं न शक्नोति। सर्वत्रापि तद् भवितुमर्हति। एवमेव अस्माकं कालस्य आरम्भः इति कुत्रचित् नास्ति। सृष्टिः यावत्पर्यन्तं सत्या इति दृश्यते तावत्पर्यन्तं कालोऽप्यस्ति। कालः पुनः अनादिः, सः अत्र प्रारभ्यते इति तु वक्तुं न शक्यते। तस्मात् सृष्टितः आरभ्य एव शास्त्रं तु भवत्येव। तस्मात् पूर्वकालादस्त्येव शास्त्रं। शास्त्रस्य कालनिर्णयः नास्ति, किन्तु शास्त्रवक्तुः कालः भिन्नो भिन्नो भवति। अथ शब्दः माङ्गलिकः इति सामान्यतया तदुच्यते। इदानीं योगानुशासनम् आरभ्यते इति अत्र सूत्रस्य तात्पर्यं। योगशास्त्रम् आरभ्यते इति। आनन्तर्यार्थे अथ शब्दः अत्र नास्ति इति इदानीं भाष्यकारः प्रदर्शयति। इदानीं वयं भाष्यम् अवलोकयामः। अथ इत्ययम् अधिकारार्थः। अथ इति यः शब्दः अस्ति सः अधिकारार्थः इति उक्तवान्। अधिकारः नाम आरम्भः इत्यर्थः। अधिकारशब्दस्य अर्थः आरम्भः। अधिकारशब्दः भिन्ने भिन्ने अर्थे अन्यत्र अन्यत्र प्रयुज्यते, किन्तु अत्र प्रारम्भार्थे एव प्रयोगः। सर्वत्र व्याख्याग्रन्थेषु एवमेव अत्र उक्तम्, अधिकारः आरम्भः। अधिक्रियते नाम आरभ्यते इत्यर्थः। धातूनाम् अनेकार्थत्वम् इत्यस्ति खलु, तद्दिशा रूढिबलात् यः अर्थः प्रसिद्धः स एव अर्थः अत्र गृह्यते। तस्मात् तत्र अधिकारशब्दः योगरूढतया प्रारम्भार्थे अस्ति इति व्याख्याग्रन्थेषु अस्ति। योगरूढतया। तर्हि अथ नाम आरम्भार्थः। योगानुशासनम् आरभ्यते इति सूत्रस्य भावार्थः। योगानुशासनं शास्त्रम् अधिकृतं वेदितव्यम्। अधिकृतं वेदितव्यं नाम आरब्धमस्ति सम्प्रति इति ज्ञातव्यम्। योगानुशासनं शास्त्रम्। योगस्य प्रतिपादकमिदं शास्त्रम् इदानीम् आरब्धम् इति ज्ञातव्यमस्ति। एकैकस्य शब्दस्य अर्थमिदानीं दर्शयति। योगः इति पूर्वमस्ति। योगानुशासनम् इत्यत्र योगः इति पूर्वं शब्दः। तस्य अर्थं प्रदर्शयति समाधिः। योगः समाधिः। योगशब्दस्य अर्थः समाधिः। अयं समीचीनः अर्थः। व्यासभाष्ये अर्थः अस्ति सः शास्त्रं सम्यक् अवलोक्य एव लिखितः अर्थः अस्ति। योगः समाधिः एव। समाधिशब्दस्य अर्थः चित्तस्य एकनिष्ठता।
एकत्र अवस्थानं तात्पर्यतः किं भवति एकाग्रता समाधिः एकाग्रता समाधि यदा सिद्धः भवति तदा योगः पूर्णतया सिद्धः इत्यर्थः गीताग्रन्थे कश्चित् श्लोकः अस्ति श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधौ अचला बुद्धिः तदा योगमवाप्स्यसि तथैव योगः अयम् सम्प्रति योगस्य भिन्नं भिन्नम् अर्थं दर्शयति स च सार्वभौमः चित्तस्य धर्मः योगः नाम समाधिः स च समाधिः चित्तस्य सार्वभौमः कश्चित् धर्मः धर्मः नाम चित्तगत गुणः चित्तस्य गुणभूतः चित्तस्य स्वभावभूतः सः धर्मः अत्र अस्ति सः सार्वभौमः इत्युक्तवान् सार्वभौमशब्दस्य कः अर्थः सर्वासु भूमिषु प्रसिद्धः सार्वभौमः सर्वासु भूमिषु यः प्रसिद्धः अस्ति सः सार्वभौमः तर्हि अत्र भूमिः का इति चेत् चित्तस्य भूमयः सन्ति भूमयः पञ्च सन्ति चित्तस्य भूमयः चित्तस्य पञ्चसु अपि भूमिकासु प्रसिद्धः अयं धर्मः इति कारणात् अयं सार्वभौमः चित्तस्य धर्मः इत्युक्तवान् तर्हि चित्तस्य पञ्चभूमयः काः इति चेत् दर्शयति क्षिप्तं मूढं विक्षिप्तम् एकाग्रं निरुद्धम् इति चित्तस्य पञ्चभूमयः क्षिप्तं मूढं विक्षिप्तम् एकाग्रं निरुद्धम् इति चित्तभूमयः इदानीम् अत्र चित्तभूमीनां सम्यक् अर्थं दर्शयति अत्र भाष्यकारः एवमत्र अस्ति क्षिप्तम् इति प्रथमभूमिका क्षिप्तं मूढं खलु द्वितीयं भवति मूढं मूढं विक्षिप्तं एकाग्रं निरुद्धम् इति चित्तस्य पञ्चभूमयः इत्युक्तवान् अयं योगः इति यः इदानीम् उक्तः स च पञ्चसु भूमिषु अपि प्रसिद्धः अत्र भूमिशब्दस्य कः अर्थः इति चेत् चित्तस्य अवस्था इत्यर्थः अवस्था एव भूमिः इति शब्देन अत्र उच्यते चित्तस्य अवस्था चित्तभूमिः तर्हि क्षिप्तं क्षिप्तं नाम तत् विषयनिष्ठम् इत्यर्थः अर्थात् इन्द्रियनालिकाद्वारा विषयनिष्ठम् इन्द्रियं विषयनिष्ठं तत् बहिः तादृशं चित्तं विक्षिप्तं न क्षिप्तम् इत्युच्यते तत्रापि किं भवति विषये चित्तं यदा तिष्ठति तदा किञ्चित् क्षणपर्यन्तं स्थिरीभवति खलु किञ्चित् क्षणं यावत् स्थैर्यं प्राप्नोति तावत् किञ्चित् क्षणपर्यन्तकस्थैर्यम् अपि योगः इत्युच्यते तदेव सः दर्शयति अपि च मूढं निद्रावस्थायां मूढं चित्तं भवति मूढं चित्तं नाम तमोगुणोपाधिकं चित्तं तमोगुणोपाधिकं चित्तं मूढं भवति तत्र अन्यत् किमपि न ज्ञायते आत्मापि न ज्ञायते परमपि किमपि न ज्ञायते अहं क्व अस्मि मत्तः भिन्नमत्र किम् अस्ति इति निद्रावस्थायाम् अस्माभिर्न ज्ञायते तत् चित्तं मूढम् इत्युच्यते
तत्रापि चित्तस्य स्थैर्यमेव अस्ति। किन्तु एतत् द्वयमपि क्षिप्तं मूढम् इत्येतत् द्वयमपि एतत् मोक्षसाधकं न भवति, आत्मस्वरूपसाधकम् एतत् न भवति इति सामान्यतया अस्माभिर्ज्ञायते। किञ्चिदालोचनं क्रियते चेत् अवगम्यते। अपि च विक्षिप्तं चित्तम् इति यदस्ति, विक्षिप्तं चित्तं नाम किञ्चित् कालपर्यन्तं ध्येये स्थित्वा पुनः गच्छति। ध्येयं नाम ध्यानार्थं स्वीकृतं वस्तु विषयः। किञ्चित् कालं यावत् स्थित्वा पुनः गच्छति, किञ्चित् तिष्ठति पुनः गच्छति, तत् विक्षिप्तम् इत्युच्यते। तर्हि विक्षिप्तावस्थायामपि किञ्चित् कालं यावत् चित्तं स्थैर्यं प्राप्नोति, तावत् स्थैर्यमपि योगः इत्युच्यते। अयं योगः यः अस्ति, अयं योगः अपि अर्थात् विक्षिप्तावस्थायां सिद्धः योगः अपि मोक्षसाधकः नास्ति इति दर्शयति। अत्र भाष्यकारः दर्शयति, तत्र विक्षिप्ते चेतसि विक्षेपोपसर्जनीभूतः समाधिः न योगपक्षे वर्तते। विक्षेपोपसर्जनीभूतः समाधिः योगपक्षे नास्ति। विक्षेपेण उपसर्जनीकृतः अर्थात् विक्षेपकारणात् अप्रधानीकृतः योगः। विक्षेपावस्थायां किं भवति, विक्षेप एव मुख्यतया जायते इति कारणात् समाधिः एकाग्रता गौणी भवति, मुख्यस्थानमेव अस्य न भवति। विक्षेपेण अप्रधानीकृतः समाधिः योगपक्षे न तिष्ठति। योगपक्षे न तिष्ठति नाम वस्तुतः अस्मिन् शास्त्रे स्वरूपसाधनतया यः योगः वक्तुमिष्टः तद्योगपक्षे अयं न तिष्ठति इत्यर्थः। व्युत्पत्तिबलात् तु योगः इति पंचसु भूमिषु वक्तुं शक्यः, पंचसु भूमिषु वक्तव्यं, यतोहि सार्वभौमः चित्तस्य धर्मः इति भाष्यवाक्यं। पंचसु भूमिषु किञ्चित् किञ्चित् योगः अस्ति। अत्र तु बाह्य विषयनिष्ठं चित्तं, सः योग एव न भवति। द्वितीयावस्थायां मूढं चित्तं योग एव न भवति, अर्थात् मोक्षसाधकयोगः अयं न भवति। तृतीयतः स्थितं यदस्ति एतद् ध्येयपदार्थे किञ्चित् कालं तिष्ठति। ध्यानयोगे कृष्णेन एकः श्लोकः उक्तः अस्ति, यतो यतो निश्चलति मनश्चञ्चलमस्थिरं ततस्ततो मेतत् आत्मन्येव वशं नयेत्। अर्थात ध्येय पदार्थात् मनः निस्सरति, बहिर्गच्छति इत्यर्थः। सा अवस्था एव विक्षिप्तावस्था। एषा अवस्था अपि यः योगः इत्युच्यते अस्माभिः, सः योगः अपि प्रकृतयोगशास्त्रे तात्पर्यत्वेन विवक्षितः यः योगः तत्पक्षे अयं न तिष्ठति। शब्दबलात् तु वक्तुं शक्यते, तात्पर्यतः सः योगः अस्माकं न इष्टः। तद् दर्शयति। तत्र विक्षिप्ते चेतसि विक्षिप्ते चित्ते विक्षेपोपसर्जनीभूतः विक्षेपकारणात् अप्रधानीकृतः समाधिः योगपक्षे न वर्तते। योगपक्षे सः न तिष्ठति। यस्तु एकाग्रे चेतसि सद्भूतमर्थं प्रद्योतयति क्षिणोति च क्लेशान् कर्मबन्धनानि श्लथयति निरोधाभिमुखं करोति सः संप्रज्ञातो योगः इत्याख्यायते। इदानीम् एकाग्रम् इत्यस्ति। एकाग्रशब्दस्य कः अर्थः इति चेत्, अग्रशब्दस्य अर्थः अन्तभागः। अग्रशब्दस्य अर्थः अन्तभागः। वयं सीवनात् पूर्वं सीवनं कर्तुम् इष्ट्वा किं कुर्मः, सूच्याः रन्ध्रे तन्तुं प्रवेशयामः। प्रवेशनात् पूर्वं किं कुर्मः, तन्तुम् एकाग्रं कुर्मः। एकाग्रं नाम किं भवति, तत्र अनेके अन्ताः न स्युः। अनेके अन्ताः
तिष्ठन्ति चेत् अस्य सम्यक् गमनं न भवति, प्रवेशः न भवति रन्ध्रे। तर्हि तत् किं कुर्मः, एवं कृत्वा एकाग्रं कुर्मः, अर्थात् एक एव अन्तः तत्र स्यात्, तदा एव तत् प्रविशति, रन्ध्रं प्रविशति। चित्तमपि तथा अनेकाग्रं भवति चेत् तत् कार्यक्षमं न भवति योगे। एकाग्रं चित्तम् एव योगे कार्यक्षमम्। एकाग्रं चित्तं नाम केवलम् एकवृत्त्यात्मकं चित्तम् इत्यर्थः। अर्थात् यत्किञ्चित् एकस्मिन् ध्येयपदार्थे, ध्येयपदार्थः नाम ध्यानार्थम् अस्माभिः अवलम्बितः पदार्थः, विषयः, अर्थः। ध्यानार्थं यत्किञ्चित् ग्रहीतुं शक्यमस्ति इति अग्रे सूत्रकारयो वर्णयति। यत्किञ्चित् रूपमपि ग्रहीतुं शक्यं, शिवलिङ्गं, विष्णोः आकृतिः, अथवा सूर्यचन्द्रादिज्योतिः, गोलकं, यत्किञ्चित् ग्रहीतुं शक्यमस्ति। तत्र एकनिष्ठं भवति यदा चित्तं, तदा किं भवति, चित्तम् आलोचयन्तु, चन्द्रः केनचित् ध्यानार्थं स्वीकृतः अस्ति चित्ते, चन्द्रस्य कल्पना चित्ते सम्भवति, तदा चित्तं चन्द्रात्मना व्यवस्थितं भवति। चन्द्रभिन्नं चित्ते नैव उदेति। चन्द्रभिन्नं चिन्तनं किमपि चित्ते न सम्भवति चेत् तदा चित्तम् एकाग्रं जातम् इत्यर्थः। अर्थात् चन्द्रमात्रवृत्तिकं चित्तं, चन्द्रमात्रवृत्तिकं चित्तम् एकाग्रं भवति। एवं यत्किञ्चित् एकध्येयपदार्थमात्रवृत्तिकं चित्तम् एकाग्रम् इत्युच्यते। एकाग्रं चित्तं यदस्ति तत् कीदृशम् इति चेत् वर्णयति। एकाग्रे चेतसि सद्भूतमर्थं प्रद्योतयति। सद्भूतमर्थं प्रद्योतयति। सद्भूतमर्थं नाम यथार्थं विषयं प्रद्योतयति, प्रकाशयति, दर्शयति। कः इति चेत् समाधिः योगः। योगः तत्काले वास्तविकमर्थं दर्शयति इत्यर्थः। क्षिणोति च क्लेशान्। क्लेशाः पञ्च अग्रे वर्णयिष्यन्ते अस्मिन्नेव ग्रन्थे। पञ्च क्लेशाः सन्ति। अविद्या, अस्मिता, रागः, द्वेषः, अभिनिवेशः इति पञ्च क्लेशाः सन्ति। ते सूत्रेण अग्रिमपादे वर्णयिष्यन्ते, भाष्ये तु मध्ये एव आगच्छन्ति। अविद्या, अस्मिता, रागः, द्वेषः, अभिनिवेशः इति पञ्चक्लेशाः अग्रेव अस्मिन् पादे एव भाष्ये भवन्ति। ते पञ्चक्लेशाः पञ्चभिः क्लेशैः एव अस्य पुरुषस्य अर्थात् जीवात्मनः संसारः अस्ति इत्युच्यते। क्लेशान् क्षिणोति अयम्। क्षिणोति नाम क्षपयति। क्षिणोति, क्षपयति, क्षीणं करोति। अपि च कर्मबन्धनानि श्लथयति। प्रारब्धादि कर्मबन्धनानि पुरुषस्य ये सन्ति तानि बन्धनानि श्लथयति। श्लथयति नाम का अर्थः, शिथिलीकरोति। शिथिलीकरोति, लूज करोति। कर्मबन्धनानि श्लथयति। अपि च निरोधाभिमुखं करोति। चित्तं निरोधाभिमुखं करोति। चित्तस्य निरोधः एव अन्तिमतया प्राप्तव्यं फलमस्ति अस्माकम् अत्र साधनमार्गे। चित्तस्य अन्तिमावस्था निरुद्धावस्था इति। अतएव निरुद्धम् इति अन्ते उक्तमस्ति खलु। निरुद्धं चित्तस्य अन्तिमावस्था। निरोधानन्तरं चित्तं न भवति। निरोधः इति शब्दस्य अर्थः एव लयः इत्यर्थः। निरोधाभिमुखं करोति। चित्तं किं, चित्तं निरोधाभिमुखं करोति समाधिः। अर्थात् निरोधं प्रति गन्तुं योग्यतां जनयति इत्यर्थः। निरुद्धावस्थां प्राप्तुं योग्यतां जनयति। सः संप्रज्ञातो योगः इत्याख्यायते। एतद् अग्रे आगच्छति। संप्रज्ञातसमाधिः इति। तत्र शब्दद्वयमस्ति। संप्रज्ञातसमाधिः, असंप्रज्ञातसमाधिः इत्यस्ति। तस्य सामान्यमर्थम् इदानीं किञ्चित् ज्ञानार्थम् अहं वक्ष्यामि।
संप्रज्ञातसमाधिः। समाधिशब्दस्य अर्थः एकाग्रता। संप्रज्ञातसमाधिशब्दस्य कः अर्थः इति चेत् यत्किञ्चित् एक विषये चित्तं तिष्ठति चेत् तदा किं भवति, चित्ते यत्किञ्चित् एकः ध्येयपदार्थः ज्ञायमानः तिष्ठति। यथा इदानीं मया पूर्वम् उक्तं, चन्द्रे यदि चित्तं स्थिरीभूतमस्ति तर्हि चन्द्रः अत्र चित्ते ज्ञायमानः अस्ति। चन्द्रभिन्नं यत्किञ्चित् वस्तु अत्र ज्ञायमानं नास्ति, चन्द्रस्तु ज्ञायमानः अस्ति। तस्मात् यत्किञ्चित् एकं वस्तु यत्र ज्ञायमानं तिष्ठति तादृशः समाधिः संप्रज्ञातसमाधिः इत्युच्यते। यत्किञ्चित् संप्रज्ञायते अत्र, यस्मिन् समाधौ यत्किञ्चित् संप्रज्ञायमानं तिष्ठति सः समाधिः संप्रज्ञातसमाधिः। संप्रज्ञायमानः अस्ति। निरुद्धावस्थायां किमपि न संप्रज्ञायते, तस्य नाम असंप्रज्ञातसमाधिः इति। निरुद्धावस्थायाम् असंप्रज्ञातसमाधिः। निरुद्धावस्था नाम कीदृशी भवति इति चेत् एका अपि चित्तवृत्तिः न भवति। एकाग्रावस्थायाम् एका वृत्तिस्तिष्ठति, निरुद्धावस्थायाम् एकापि चित्तवृत्तिर्न भवति। तदा चित्तं पूर्णतया निरुद्धम् इत्यर्थः। निरुद्धं लीनं जातम् अस्ति। चित्तं नाम वस्तुतः किम् अस्ति, चित्तं नाम तत् वृत्ति नाम पिण्डभूतम्। यदि वृत्तयः न सम्भवन्ति तर्हि चित्तमपि न भवति। एतत् श्रीरामकृष्णप्रभृतिभिः बहु सम्यक् उक्तं। तैः उक्तं तत् पलाण्डुवत् भवति इति। पलाण्डुः इति यत् गोलकं दृश्यते तद् वस्तुतः न गोलकम्। तत् अनेकेषाम् आवरणानां पिण्डः गोलकम् इति दृश्यते। आवरणानि यदा निष्कास्यन्ते तदा गोलकं न तिष्ठति। एवं चित्तवृत्तीनाम् अनुत्पत्तिः यदा जायते तदा चित्तस्य सत्ता न भवति। चित्तं नाम तादृशं। केचित् जनाः किं चिन्तयन्ति, चित्तम् एकत्र स्थापयेत् इति। चित्तस्य एकत्र स्थापनं योगशास्त्रस्य अन्तिमं लक्ष्यं नास्ति। चित्तम् अस्माकं नावश्यकम्। चित्तवृत्तिरेव न उत्पद्येत, तदर्थमेव शास्त्रमनुष्ठातव्यम् अस्ति। चित्तवृत्तेरनुत्पत्त्यर्थं पूर्वं चित्तवृत्तेः किञ्चित् निरोधः नाम निग्रहः क्रियते। निरोधशब्दस्य भिन्न एव अर्थः शास्त्रे अस्ति। लोके यः निग्रहः कंट्रोलिंग इति अर्थः, सः अर्थः निरोधशब्दस्य योगशास्त्रे न भवति। अत एव मया पूर्वस्मिन् वर्गे उक्तं, शास्त्राणां साम्प्रदायिकज्ञानधारणपूर्वकम् अध्ययनं कर्तव्यं भवति। साम्प्रदायिकम् अध्ययनं नास्ति चेत् योगशास्त्रस्य यत्किञ्चित् व्याख्यानं भवति। पूर्वं कश्चित् योगाध्यापकः उक्तवान् आसीत्, घेरण्डसंहिता, हठयोगप्रदीपिका इत्यादिषु हठयोगः यः प्रतिपादितः अस्ति सः तथा प्रामाणिकः नास्ति। किन्तु अस्माभिः सूर्यनमस्कारः, आसनानि, कपालभातिः, प्राणायामः इत्यादयः योगशब्दवाच्याः अर्थाः ये पाठ्यन्ते ते पातञ्जलयोगानुसारेण पाठ्यन्ते इत्युक्तवान् आसीत्। पातञ्जलयोगः प्रमाणभूतः इति। किन्तु पातञ्जलयोगशास्त्रे सूर्यनमस्कारः नास्ति, आसनानि न सन्ति, कपालभातिर्नास्ति, प्राणायामः नास्ति। तैः यः प्राणायामः इत्युच्यते स उज्जायी इति भवतु, अथवा अनुलोम विलोम प्राणायामः, अथवा भस्त्रिका, कपालभाति इति प्राणायामः सा क्रिया अस्ति। हठयोगशास्त्रे क्रिया इति काश्चन सन्ति, क्रियायाम् अन्तर्भवति कपालभातिः। पातञ्जलयोगे ते सर्वे न सन्ति। तेन ज्ञायते पातञ्जलयोगग्रन्थम् अयं न दृष्टवान्।
तस्मात् योगस्य यथाकथञ्चित् अर्थः गृहीतो भवति। तादृशैः किं जातम्, अस्मिन् काले किं जातमस्ति, अस्मिन् काले योगः नाम एक्ससैस् इत्यर्थः आगतः। योगः नाम एक्ससैस्। अपि च योगस्य परमोद्देशः कः इति चेत् स्वास्थ्यलाभः। एवं वर्ण्यते खलु अत्र। स्वास्थ्यलाभः नास्ति चेत् योगस्य अनुष्ठानं कोऽपि न करोति। स्वास्थ्यलाभः अस्ति इति कारणात् योगस्य अनुष्ठानं जनाः अत्र कुर्वन्ति। टीवी मध्ये सर्वत्र एव प्रचलति योगः। स्वास्थ्यं नास्ति, आत्मोन्नतिः अस्ति इति चेत् आत्मोन्नतिरिदानीं मास्तु, वार्धक्ये कदाचित् अवलोकयामः इति केचित् तत् पार्श्वे स्थापयन्ति, केचित् तस्य आघ्राणमपि न कुर्वन्ति। एवम् अवस्था अस्ति योगस्य। अतः एव मया उक्तं योगशास्त्रस्य शब्दानाम् अभिप्रायः यः अस्ति सः परम्परया ज्ञातव्यः। परम्परया ज्ञानं विना सः सम्यक् न प्राप्नोति। सः सम्प्रज्ञातो योगः इत्याख्यायते। चित्तम् एक ध्येय पदार्थवृत्तिकं यदा भवति तदा सम्प्रज्ञातसमाधिः इति सः योगः एव उच्यते। योगस्यैव नामान्तरं तत्। तर्हि किमस्ति, अत्रापि योगः अस्ति। क्षिप्तावस्थायां, मूढावस्थायां योगः अस्ति, विक्षिप्तावस्थायां योगः अस्ति, एकाग्रावस्थायां योगः अस्ति। किन्तु अत्र तिसृषु भूमिकासु यः योगः जायते, अयम् अस्माकं शास्त्रे योगत्वेन न विवक्षितः। अयं साध्यत्वेन न उच्यते इदानीम् अस्माभिः। साध्यत्वेन केवलम् अयं योगः, अयं योगः। अर्थात् चतुर्थभूमिकायां पञ्चमभूमिकायां च यः योगः जायते सः इदानीं शास्त्रे साध्यत्वेन योगः योगः इत्युच्यते। एकाग्रम् इति या अवस्था अस्ति तत्र जायमानस्य योगस्य अपरं नामधेयं सम्प्रज्ञातसमाधिः। सम्प्रज्ञातो योगः, योगः समाधिः। सम्प्रज्ञात इति किमर्थम् उच्यते इति चेत् तस्याम् अवस्थायां ध्येयस्य पदार्थस्य परिपूर्णज्ञानं भवति। तस्य सद्भूतमर्थं प्रद्योतयति इत्यादिकमस्ति खलु। सम्यक् ज्ञानं दर्शयति तत्। सम्प्रज्ञातसमाधिः इत्युच्यते। सम्प्रज्ञातसमाधिरेव अस्माकं न भवति। सम्प्रज्ञातसमाध्यनन्तरं निरुद्धावस्था अस्ति। निरुद्धावस्थामपि अतिक्रम्य यदा वयं गच्छामः तदा स्वरूपलाभः भवति। स्वरूपलाभः बहुदूरे तिष्ठति। अन्यथा सर्वे एव मोक्षं प्राप्नुवन्ति स्म। अतः अस्माभिः अत्र बहु चिन्तनीयं किमपि नास्ति। कृष्णेन तत् समाहितमस्ति पूर्वकाले एव। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये, तेषां मध्येपि कश्चिन् मां वेत्ति तत्त्वतः। विरलतया एव तादृशीं सिद्धिं प्राप्नुवन्ति। तस्मात् तत्र चिन्ता न करणीया अस्ति। केऽपि न सन्ति खलु इदानीम् इति न चिन्तयेत्। विरलतया एव ते सम्भवन्ति महापुरुषाः। इतः परं किम् उक्तवान्, स च वितर्कानुगतः, विचारानुगतः, आनन्दानुगतः, अस्मितानुगतः इत्युपरिष्टात् प्रवेदयिष्यामः। सम्प्रज्ञातसमाधेः अपि चतस्रः अवस्थाः जायन्ते। सम्प्रज्ञातसमाधि इति अत्र अस्ति खलु चित्तस्य अवस्थायाम्। अत्रापि चतस्रः अवस्थाः अथवा चत्वारः स्तराः जायन्ते इति वयं परं ज्ञापयिष्यामः। ताः काः इति चेत् वितर्कः, विचारः, आनन्दः, अस्मिता इति पञ्चस्तराः सन्ति। तत्र अनुगतः योगः समाधिः, आनन्दानुगतः, अस्मितानुगतः इति उच्यते। वितर्कानुगतः
विचारानुगतः, आनन्दानुगतः, अस्मितानुगतः इति उपरिष्टात् अर्थात् परम् अग्रे प्रवेदयिष्यामः, ज्ञापयिष्यामः, वर्णयिष्यामः। सर्ववृत्तिनिरोधे तु असंप्रज्ञातः समाधिः। सर्वासां वृत्तीनां निरोधः यदा जायते तदा असंप्रज्ञातः समाधिर्भवति। सर्ववृत्तीनां निरोधे तु असंप्रज्ञातः समाधिः। असंप्रज्ञात इति शब्दस्य अर्थः एव किमपि संप्रज्ञातं तत्र न तिष्ठति इति कारणात् असंप्रज्ञातः समाधिः। न संप्रज्ञातं किमपि अस्ति अत्र, तस्मात् अयम् असंप्रज्ञातः समाधिः। निरुद्धावस्था नाम तथा भवति। निरोधावस्थायां किमपि न भवति। निरोधः एव। योगशास्त्रे वर्णितः निरोधः यः अस्ति सः निद्रातः अपि भिन्नः। निद्रायामपि एका वृत्तिः तिष्ठति इति अत्र योगशास्त्रे उच्यते। निद्रा अपि चित्तवृत्तिः इत्यस्ति। निरुद्धावस्था नास्ति। निरुद्धावस्था निद्रातः अपि भिन्ना। निद्रायां प्रायः चित्तं नास्ति इति अस्माभिरुच्यते, किन्तु निद्रायामपि चित्तमस्ति इति अत्र योगशास्त्रे उच्यते। चित्तस्य पञ्च वृत्तयः याः सन्ति तासु अन्यतमवृत्तिर्भवति निद्रा। निद्रा अपि चित्तवृत्तिः। निरुद्धावस्था नाम जाग्रदवस्था नास्ति, स्वप्नावस्था नास्ति, निद्रावस्था अपि नास्ति, स्वरूपावस्था अपि नास्ति। विलक्षणा एव अवस्था निरुद्धम् इति स्थितिः। एवं योगस्य किञ्चित् स्थूलं परिचयं प्रदत्तवान्। योगः नाम कः इति चेत् वस्तुतः योगः नाम एकाग्रम् इति भूमिकायां चित्तस्य स्थैर्यम् अयं प्राथमिकः योगः। अत्र परिपक्वस्य जनस्य चित्तं निरोधाभिमुखं सम्पद्यते। निरुद्धावस्थां प्राप्तुं योग्यतां प्राप्नोति। तदनन्तरम् अत्र निरोधः जायते चित्तस्य। निरोधः नाम चित्तवृत्तीनां तत्र उत्पत्तिः अथवा स्थितिरेव न भवति। चित्तवृत्तीनाम् अभावः निरोधः भवति। एवम् अस्य भाष्यस्य साधारणः अर्थः अस्ति। तत्र व्याख्यानानि अपि अन्यानि सन्ति। व्याख्यानानि गृह्णीमश्चेत् अनेकधा तत्र वक्तुं शक्यते। अस्माकं समयोपि नास्ति, अपि च आवश्यकता अपि सम्प्रति नास्ति। तदनन्तरं द्वितीयसूत्रम्। द्वितीयसूत्रमस्ति इदानीं योगः नाम कः इति एतौ द्वौ योगशब्दवाच्यौ। एकाग्रं निरुद्धम् इति एतौ द्वौ योगशब्दवाच्यौ स्तः। अपराः तिस्रः अवस्थाः याः सन्ति ताः योगशब्दवाच्याः न भवन्ति। अत्र शब्दबलात् तु वक्तुं शक्याः, किन्तु शास्त्रेण तात्पर्यतः साध्यत्वेन वा न विवक्षिताः। इदानीं तादृशस्य योगस्य अनुष्ठेयत्वेन साध्यत्वेन सम्प्रति वर्णितस्य योगस्य लक्षणाभिधित्सया, तस्य लक्षणाभिधित्सया, लक्षणम् अभिधातुं वक्तुम् इच्छया इदं प्रववृते। प्रवृत्ते नाम एतत् सूत्रमिदानीं प्रवृत्तमस्ति, आरब्धमस्ति। प्रववृते लक्षणाभिधित्सया इदं सूत्रं प्रववृते। इदं सूत्रं बहु प्रसिद्धमस्ति। द्वितीयं सूत्रं प्रायः सर्वैरेव ज्ञायते,
एतत् योगश्चित्तवृत्तिनिरोधः इति सूत्रं। योगः चित्तवृत्तिनिरोधः। योगशब्दस्य अर्थः अयम् इति इदानीं दर्शयन् अस्ति सूत्रे। चित्तवृत्तीनां निरोधः। पुराणश्लोकः अस्ति, भविष्यपुराणादिषु अनेकत्र तद् दृश्यते अयं श्लोकः। मन एव मनुष्याणां कारणं बन्धमोक्षयोः इति। बन्धस्य मोक्षस्य च कारणं मनः। लोकाभिमुख्येन चित्तं यदा प्रवर्तते तदा तत् चित्तमेव बन्धकारणं। लोकं तदेव चित्तं। लोकं त्यक्त्वा यदा तिष्ठति, विरक्तं यदा जायते तदा तदेव चित्तम् आत्मनः मोक्षे हेतुः। मनसैवानुद्रष्टव्यम् इत्यस्ति बृहदारण्यके। मनसा एव तत् साधनीयं भवति। गीताभाष्यस्य एकं वाक्यमस्ति, शास्त्राचार्योपदेशशमदमादि संस्कृतं मनः आत्मदर्शने करणम्। आत्मसाक्षात्कारे साधनं किम् इति चेत् शास्त्र आचार्योपदेश अर्थात गुरूपदेश शम दमादि संस्कृतं मनः, परिशुद्धं मनः आत्मदर्शने आत्मसाक्षात्कारे साधनं भवति। आत्मदर्शने करणम्। मनसा एव तत् सम्पादनीयमस्ति इदानीं। तस्मात् मनसः शिक्षणार्थं, मनसः परिष्कारार्थमेव शास्त्रोपदेशः, शास्त्रानुष्ठानम् उक्तमस्ति। शास्त्रीयमनुष्ठानं चित्तसंस्कारार्थं। चित्तसंस्कार एव अन्ततः अस्ति। आत्मनः संस्कारः नास्ति। आत्मा नाम निरवयवः स्वयं ज्योतिः इति कारणात् संस्कारः आत्मनः नास्ति। संस्कारः चित्तस्यैव, यतोहि चित्तं बन्धकम् अस्ति। कथं बन्धकम् इति चेत् चित्तम् आत्मनि उपाधिं जनयति खलु। चित्तकारणादेव सर्वमागतमस्ति। चित्तं बुद्धिः अन्तःकरणम् इत्येतत् समानतया अत्र प्रयुज्यते। चेतः, एते सर्वे शब्दाः अत्र योगशास्त्रे समानार्थाः सन्ति। एतत् पूर्वमेव वक्तुं शक्यं, पूर्वमुच्यते चेत् सम्यक्। युष्माभिः तत् पूर्वं ज्ञातमेव अस्ति, तथापि इदानीं स्मर्यते चेत् सम्यक् भवति। जपास्फटिकदृष्टान्तः। स्फटिकमणेः पार्श्वे जपापुष्पं यदा स्थापयामः तदा जपापुष्पस्य यः रक्तिमा भवति, यः रक्तवर्णः, सः अत्र स्फटिके अपि प्रविष्टो भवति। तदा स्फटिकं पृच्छामः वयं, तव वर्णः कः इदानीम् अनुभूयते? स्फटिकः कथयति, इदानीम् अहं रक्तोऽस्मि। पूर्वं कथम् आसम् इत्यपि अस्य इदानीं नास्ति। श्वेतो वा कः इत्यपि अस्य ज्ञानं न भवति, तथा विस्मरणं जायते। एवं बुद्धि इन्द्रिय देहादीनां सन्निधौ आत्मा अपि स्वस्वरूपं विस्मृत्य बुद्धिस्वरूपम् आत्मनः इति स्वीकृत्य तिष्ठति। अयं रक्तवर्णः यः अस्ति, सः वर्णः वस्तुतः पुष्पस्य अस्ति। सः पुष्पस्य वर्णः स्फटिकमणिं न स्पृष्टवान् अस्ति। सः वस्तुतः स्पर्शे एव नैव जातः, संयोगसम्बन्धः एव न जातः अस्ति, तथापि अहं रक्तोऽस्मि इति मन्यते। एवमेव अस्माकं बुद्धौ यद्यदस्ति, यथा अहं मनुष्यः, स्थूलः, कृशः, ईदृशः तादृशः अस्मि, एतत् करोमि तत् करोमि इत्यादि यत् अस्माकं मनसि भावनाः भवन्ति, तत्तत् अहम् अथवा मम इति मन्यामहे। अहमिदानीं सन्तुष्टः, अहमिदानीं क्रुद्धः, खिन्नः, एवम् अनुभवामः। तर्हि आत्मनः आवरणात्मना आत्मानं परितयति चित्तं भवति। चित्तस्य प्रभावः आत्मनि।
बुद्धौ चित्ते यत्तिष्ठति तद् आत्मा मम इति मन्यते तत् सान्निध्यात् अहंकार विमूढात्मा कर्ता अहम इति मन्यते इति उक्तमस्ति। एतत् युष्माभिः प्रायः वेदान्तसारे वा कुत्रचित् अधीतं स्यात् ईदृशमेव। तस्य नाम अध्यासः इत्युच्यते खलु। तत्र अध्यासः इत्युच्यते। आत्मानात्मनोः अन्योन्य अध्यासः। आत्मा पुरुषः, अनात्मा नाम अंतःकरणादिकम् आत्मभिन्नम्। आत्मानात्मनोः अन्योन्य अध्यासः। तत्कारणात् किम् अस्ति? चित्तमेव प्रतिबन्धकम्। इदानीं चित्तम् इदानीं निवारणे चल्हट् इति चित्तं प्रति इदानीं वक्तव्यमस्ति। वयं किं कुर्मः? चित्तं रक्षामः, चित्तं वर्धयामः। किन्तु चित्तमिदानीं रिक्तीकर्तव्यं। रिक्तीकर्तव्यं नाम खाली पात्रवत् चित्तमपि नावश्यकं। चित्तस्य रिक्तीकरणं नाम चित्तमेव नष्टं भवति। यथा इन्धनाभावे अग्निरेव न तिष्ठति। दग्धं दग्धं भूत्वा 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 अन्ते अग्निरेव न तिष्ठति। युष्माकं तत् धूना इत्यादिकं स्थापयितुं तत् क्रियते। किम् उच्यते मार्केट् मध्ये? टकिया एवं किमपि उच्यते खलु। तस्य दाहं कुर्वन्तु, तदा किं भवति? अग्निर्ज्वलति, अंगारवत् ज्वलति। किन्तु ज्वलनकार्यं यदा पूर्णं भवति परम् अग्निः न तिष्ठति इन्धनाभावात्। अग्निः तिष्ठति न ज्वलति इति तु नास्ति। एवमेव चित्तमपि। वृत्तिः यदा शान्ता भवति तदा चित्तमेव न तिष्ठति। तद् चित्तस्य वैचित्र्यं। चित्तम् अनावश्यकम् अस्माकं कृते। तदर्थमेव इदानीं योगशिक्षणम्। पश्यन्तु, योगः चित्तवृत्तिनिरोधः इत्यस्ति। निरोधशब्दस्य सामान्यतया अर्थं गृह्णन्ति। निरोधः नाम निग्रहः, कंट्रोल इति अर्थं सामान्यतया लोके गृह्णन्ति। स च अर्थः शास्त्रे न विवक्षितः। सः अर्थः न भवति। चित्तस्य तथा कंट्रोल न भवति। संस्कारम् अन्तः संस्थाप्य चित्तस्य निग्रहणम् इति न भवति। यथा स्विच ऑन कृत्वा वयर् मध्ये विद्युतः कंट्रोल इति भवति वा? न भवति। तन्नैव भवति। स्विच ऑन कर्तव्यं चेत् न स्विच ऑन क्रियते चेत् विद्युत् प्रवहति एव। संस्कारः यावत् पर्यन्तं तिष्ठति तावत् पर्यन्तं चित्तरूप अग्निः ज्वलति एव। तन्निग्रहो न भवति। तत् पूर्वं मन्तव्यं। तर्हि किं कर्तव्यमस्ति? चित्तवृत्तीनाम् उत्पत्तौ बीजभूतः यः संस्कारः कर्म इत्युच्यते अस्माभिः, तस्य निर्बीजीकरणं कर्तव्यमस्ति। स एव साधनमार्गः। चित्तवृत्ति उत्पत्तौ बीजभूतः संस्कारः नष्टो भवति चेत् चित्तमेव न तिष्ठति। चित्तम् अनावश्यकम्। संस्कारं संस्थाप्य चित्तस्य कंट्रोल इति तु न भवति। तत् कल्पना मात्रम्। किमर्थं न स्यात् इति आधुनिकाः पृच्छेयुः। तत्सर्वं साम्प्रदायिकं नास्ति, प्राक्टिकल् न। साम्प्रदायिकं ज्ञानं नाम तत् प्राक्टिकल्। तत् सैकल् यानं यदस्ति तत् चक्रद्वयमस्ति चेत् कथं प्रचलति तत् इति वृद्धाः पूर्वकाले पृष्टवन्तः इति। अरे चक्रम् एकस्य चक्रस्य पृष्ठतः अन्यत् चक्रम् एवम् अस्ति चेत् यानं पतेत् खलु एवम्। अरे न पतति। एतत् प्राक्टिकल्। तस्मात् प्राक्टिकल् कल्पनातः अत्यन्तं भिन्नं भवति। चित्तस्य निग्रहः नाम न तथा। तस्मात् शास्त्रे उक्तं चित्तशुद्धिः इति। चित्तशुद्धिः सम्पादनीया। चित्तशुद्धिः नाम चित्तमालिन्यकारकाणां प्रारब्धादिकर्मणां प्रशमः। तदा चित्तवृत्ति चित्तशुद्धिर्भवति।
तस्मात् अत्र निरोधः, चित्तस्य निरोधः नाम चित्तस्य लयः इत्यर्थः। राजमार्तण्डवृत्ति इति भोजराजस्य योगसूत्रव्याख्यानमस्ति। भाष्यस्य अर्थः नास्ति, सूत्रस्य साक्षादर्थः अस्ति भोजराजस्य। तत्र निरोधशब्दस्य लय इत्येव अर्थः प्रदत्तः, अपि च प्राचीनग्रन्थेषु निरोधशब्दस्य लयः इत्यर्थः दृश्यते। विशिष्य बौद्धग्रन्थेषु अपि, अस्माकं ग्रन्थेषु अपि अस्ति, बौद्धग्रन्थेषु अपि निरोधशब्दस्य लयः इत्यर्थः। अनिरोधमनुत्पादं, बुद्धस्य स्तोत्रे तद्भवति। अनिरोधम् अनुत्पादं, लयः अपि यस्य नास्ति, उत्पत्तिः अपि यस्य नास्ति, तादृशं वन्दे इति। अपि च माण्डूक्यकारिका, माण्डूक्यकारिका इति ग्रन्थः अस्ति खलु। माण्डूक्योपनिषदः तात्पर्यं वर्णयन् अयं ग्रन्थः अस्ति। सः शङ्कराचार्याणां परमगुरूणां ग्रन्थः। यः कश्चित् बाह्यः इत्यपि वक्तुम् अवकाशः अत्र नास्ति। तत्र कश्चन श्लोकः अस्ति, न निरोधः न चोत्पत्तिः न बद्धो न च साधकः। परमार्थता किम् अस्ति इति चेत् निरोधोऽपि नास्ति, उत्पत्तिरपि नास्ति। तर्हि उत्पत्तिशब्दात् पूर्वम् उच्चरितस्य निरोधशब्दस्य कः अर्थः स्यात्? प्रलयः, जगत् प्रलयः एव निरोधशब्देन उच्यमानः अस्ति। लयः इत्यर्थः निरोधशब्दस्य। प्राचीनग्रन्थेषु अयं शब्दः असकृत् प्रयुक्तः अस्ति प्रलयार्थे। अत्रापि स एव अर्थः। निरोधः नाम कथं भवति? चित्तं संरक्ष्य कुत्रचित् स्थापनम्। चोराः किं कुर्वन्ति? गवादीन् प्राणिनः चोरयित्वा कुत्रचित् भवने वा गर्ते वा गोष्ठे वा कुत्रचित् बन्धनं कृत्वा स्थापयन्ति, निरोधः। तथा चित्तस्य निग्रहः न भवति। कुत्रचित् एवं चित्तम् आनीय एवं कृत्वा अत्र बन्धनं कृत्वा ग्रन्थिं कृत्वा चित्तं ए तिष्ठ अत्र, हे चित्त मा भ्रम इदानीम् इति वक्तुं न शक्यते। तस्मात् चित्तनिरोधः नाम चित्तवृत्तीनां प्रलयः। प्रलयशब्दस्य अर्थः अत्र पुनः उत्पत्तिः न स्यात् चित्तस्य। चित्तवृत्तेः अनुत्पत्तिः यथा जायते तथा करणं निरोधः। अस्माकं मनः सामान्यतः किम् अस्ति? चित्तम् आवश्यकम् इति। पर्यन्ते चित्तं नावश्यकम्। चित्तस्य नाशः यथा स्यात् तथा चित्ततः एव अनुष्ठानं कारणीयम्। एतत् कीदृशमस्ति? किञ्चित् टेररिसम् इव अस्ति। अन्यान्यराष्ट्रेषु, मया नामग्रहणं न क्रियते, अन्यान्यराष्ट्रेषु किं क्रियते? मानव बाम्ब् भवति खलु, मानवस्य एव बाम्ब्, अर्थात् मानवः एव बाम्ब् धारयित्वा कुत्रचित् गत्वा स्फोटं करोति। सोऽपि प्रणश्यति तत्र। मम मृत्युर्जायते इति सः जानाति एव। मृत्युः यथा भवति तथा सोऽपि करोति। रमणमहर्षिभिरुक्तं चित्तेनापि तथा कर्तव्यं। चित्तस्य नाशः यथा स्यात् तथा चित्तेन अनुष्ठानं कर्तव्यं, तदा स्वरूपलाभो भवति। चित्तं यावत्पर्यन्तं तिष्ठति तावत्पर्यन्तं किं भवति? अध्यासस्तु तिष्ठति एव। पुष्पं यावत्पर्यन्तं स्फटिकस्य पुरस्तात् तिष्ठति तावत्पर्यन्तं किं भवति? रक्तवर्णः तिष्ठत्येव। स्वस्वरूप अनुभवः स्फटिकस्य न सिद्ध्यति। तस्मात् चित्तमेव हठादो, अयम् अत्र सिद्धान्तः अस्ति। अतः चित्तवृत्तिनिरोधः योगः इत्युक्तम्। चित्तवृत्तीनाम् अनुत्पादः सः वस्तुतो योगः भवति। सः अस्माभिः साधनीयः, तदा स्वरूपावस्था भवति। तस्य वर्णनमपि अग्रिमसूत्रेण करोति, योगश्चित्तवृत्तिनिरोधः इति। अस्य भाष्यं वयम् अग्रिमवर्गे पश्यामः।